ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंडः एकोनत्रिंशदधिक शततमोऽध्यायः पुनःकृष्णेन गोकुलजनानां समाश्वासनम् भाण्डीरवने ब्रह्मेशाधिभिः कृता कृष्णस्य प्रार्थना ब्रह्मशापेन यादवनिधनम् द्वारकालयाधिवृत्तम् पाण्डवमोक्षणम् कलिप्राप्तिभीत्या रुदतीर्जाह्नव्याधिपुण्यनदी प्रति समाधानात्मकम् कृष्णवचनम् श्रीकृष्णस्य निजधामगमनम्। नारायण उवाच श्रीकृष्ण भगवांस्तत्र परिपूर्णतमः प्रभुः दृष्ट्वा सारोक्य मोक्षं च सद्यो गोकुलवासिनाम् उवास पञ्चभिर्गोपैर्भाण्डीरे वटमूलके ददर्श गोकुलं सर्व गोकुलं व्याकुलं तथा अरक्षकं च व्यस्तं च शून्यं वृन्दावनं वनम् योगेनामृत वृष्ट्या च कृपया च कृपानिधिः गोपीभिश्च तथा गोपैः परिपूर्णं चकारसः तथा वृन्दावनं चैव सुरम्यं च मनोहरम् गोकुलस्थाश्च गोपाश्च समाश्वासं चकारसः उवाच मधुरं वाक्यं हितं नीतं च दुर्लभम्। श्री भगवान उवाच हे गोपगण हे बंधो सुखं तिष्ठस्थिरो भव रमणं प्रियया सार्धं सुरम्यं रासमण्डलम् तावत् प्रभृति कृष्णस्य पुण्ये वृन्दावने वने अधिष्ठानं च सततं यावच्चन्द्रदेवाकरौ तथा जगाम भाण्डीरं विधाता जगतामपि स्वयं शेषश्च धर्मश्च भवान्या च भव स्वयम् सूर्यश्चापि महेन्द्रश्च चन्द्रश्चापि हुनाशनः कुबेरो वरुणश्चैव पवनश्च यमस्तथा ईशानश्चापि देवाश्च वसवोष्टौ तथैव च सर्वे ग्रहाश्च रुद्राश्च मुनयो मणवस्तथा त्वरिताशाययुः सर्वे यत्रास्ते भगवान् प्रभुः प्रणम्य दण्डवद्भूभौ तमुवाच विधि स्वयम्। ब्रह्मोवाच परिपूर्णतमब्रह्मस्वरूपनित्यविग्रह ज्योतिस्वरूपपरम नमोऽस्तु प्रकृते पर सुनिर्लिप्त निराकार साकार ध्यानहेतुना स्वेच्छामय परं धाम परमात्मन्नमोऽस्तु ते सर्वकार्य स्वरूपेश कारणानां च कारण ब्रह्मेश शेष देवेश सर्वेश ते नमोऽस्तु ते।
सरस्वतीश पद्मेश पार्वतीश परात्परा हे सावित्रीश राधेश रासेश्वर नमोस्तुते सर्वेषामाधिभूतस्वम् सर्वसर्वेश्वरस्तथा सर्वपाता च संहर्ता सृष्टिरूप नमोस्तुते त्वत्पादपद्मरजसा धन्यापूता वसुंधरा शून्यरूपा त्वयि गते हे नाथ परमं पदम् यत् पञ्चविंशत्यधिकं वर्षाणां शतकं गतम् त्यक्त्वे मां स्वपदं यासि रुदते विरहातुरां महादेव उवाच ब्रह्मणा प्रार्थितस्त्वं च समागत्य वसुन्धरां भूभारहरणं कृत्वा प्रयासि स्वपदं विभो त्रैलोक्ये पृथिवी धन्या सद्य पोता पदांकिता वयं च मुनयो धन्याः साक्षाद्दृष्ट्वा पदाम्बुजम् ध्यानासाध्यो दुराराध्यो मुनीनाम् ऊर्ध्वरेतसाम् अस्माकमपि यश्चेषः सोऽधुना चक्षुषो भुवि वासुः सर्वनिवासश्च विश्वनीयस्य लोमसो देवस्तस्य महाविष्णोर्वासुदेवो महीतले सुचिरं तपसा लब्धं सिद्धेन्द्राणां सुदुर्लभम् यत्पादपद्ममतुलं चक्षुषं सर्वजीविनाम् अनन्त उवाच त्वमनन्तो हि भगवन्नाहमेव कलांशकः विश्वैकस्ते क्षुद्रकूर्मे मशकोऽहं गजे यथा असङ्ख्यशेषा कूर्माश्च ब्रह्म विष्णु शिवात्मकाः असङ्ख्यानि च विश्वानि तेषामीश स्वयं भवान् अस्माकमीदृशं नाथ सुदीनं क्व भविष्यति स्वप्नादृष्टश्च यश्चेषः सदृष्ट सर्वजीविनां नात्तप्रयासि गोलोकं पूतां कृत्वा वसुन्धराम् कामनाथां रुदन्तीं च निमग्नां शोकसागरे देवा ऊचुः वेदास्तोत्रं न शक्तायं ब्रह्मेशानादयस्तथा तमेव स्तवनं किं वा वयं कुर्मो नमोऽस्तु ते इत्येवमुक्त्वा देवास्ते प्रययोर्द्वारकां पुरीं तत्रस्थं भगवन्तं च द्रष्टुं शीघ्रं मुदान्विताः अथ तेषां च गोपाला ययुर्गोलोकमुत्तमम् प्रतिवेकं पिता भीता चलन्त सप्त सागराः हतश्रियं द्वारकां च त्यक्त्वा च ब्रह्मशापतः मूर्तिं कदम्बमूलस्थां विवेश राधिकेश्वरः ते सर्वे चैरकायुद्धे निपेतुर्यादवस्तथा चितामारुह्य देव्यश्च प्रययो स्वामिभिः सह अर्जुनस्वपुरं गत्वा समुवाच युधिष्ठिरं स राजा भ्रातृभिः सार्धं ययौ स्वर्गं च भार्यया
दृष्ट्वा कदम्बमूलस्थं तिष्ठन्तं परमेश्वरं देवा ब्रह्मादयस्ते च प्रणेमुर्भक्तिपूर्वकम् तुष्टुः परमात्मानं देवं नारायणं प्रभुं श्यामं किशोरवयसं भूषितं रत्नभूषणैः वह्निशुद्धां शोकाधानं शोभितं वनमालया अतीव सुन्दरं शान्तं लक्ष्मीकान्तं मनोहरम् व्याधास्त्र संयुतं पाद पद्मं पद्मादि वन्दितं दृष्ट्वा ब्रह्मादि देवां स्थानभयं सस्मितं ददो पृथिवीं तां समाश्वास्य रुदतीं प्रेम विह्वलां व्याधं प्रस्तापयामास परं स्वपदमुत्तमम् बलस्य तेजशेषे च विवेश परमद्भुतम् प्रद्युम्नस्य च कामे वै वाणीरुद्धस्य ब्रह्मणि अयोनि सम्भवा देवी महालक्ष्मीश्च रुक्मिणी वैकुण्ठं प्रययौ साक्षात् स्वशरीरेण नारद सत्यभामा पृथिव्यां च विवेश कमलालया स्वयं जाम्बवती देवी पार्वत्यां विश्वमातरी या या देव्यश्च यासां चाप्यंश रूपाश्च भूतले तस्यां तस्यां प्रविविशोस्ता एव च पृथक् पृथक् साम्बस्य तेजस्कन्दे च विवेश परमद्भुतम् कश्यपेवसो देवश्चाप्यदिव्यां देवकी तथा रुक्मिणी मन्दिरं त्यक्त्वा समस्तां द्वारकां पुरीं सज्जग्राहसमुद्रश्च प्रफुल्लवदनेक्षणः लपणोद समागत्य तुष्टावपुरुषोत्तमम् रुरोद तद्वियोगेन साश्रुनेत्रश्च विह्वलः गंगा सरस्वती पद्मावती च यमुना तथा गोदावरी स्वर्णरेखा कावेरी नर्मदा मुनि शरावती बाहृदा च कृतमाला च पुण्यदा समाययोश्च ता सर्वाः प्रणेमो परमेश्वरम् उवाच जाह्नवी देवी रुदते परमेश्वरम् सश्रुनेत्रातिदीना सा विरहज्वरकातरा भागीरथ युवाच हे नाथ रमणश्रेष्ठ यासि गोलोकमुत्तमम् अस्माकं का गतिश्चात्र भविष्यति कलौ युगे श्रीभगवान् उवाच कले पञ्चसहस्राणि वर्षाणि तिष्ठ भूतले पापाणि पापिनो याणि तुभ्यं दास्यन्ति स्नानत मन्मन्त्रोपासकस्पर्शात् भस्मीभूतानि तत्क्षणात् भविष्यन्ति दर्शनाच्च स्नानादेव हि जाह्नवी हरेर्नामानि यत्रैव पुराणानि भवन्ति हि तत्र गत्वा सावधानमाभिः सार्धं च श्रोष्यसि
पुराण श्रवण चैव हरेर्नामानु कीर्तनात् भस्मी भूतानि पापानि ब्रह्महत्यादिकानि च भस्मी भूतानि तान्येव वैष्णवालिङ्गनेन च तृणानि शुष्ककष्ठानि दहन्ति पावका यथा तथापि वैष्णवालोके पापानि पापिनामपि पृथिव्यां यानि तीर्थानि पुण्यान्यपि च जाह्नवी मद्भक्तानां शरीरेषु सन्ति पूतेषु सन्ततम् मद्भक्तपादरजसा सद्यपूता वसुन्धरा सद्यपूतानि तीर्थानि सद्यपूतं जगत्तथा मन्मन्त्रोपासका विप्रा एव मधुचेष्टभोजिनः मामेव नित्यं ध्यायन्ते ते मत्प्राणाधिका प्रियाः तदुपस्पर्शमात्रेण पूतो वायुश्च पावकः कलेर्दशसहस्राणि मद्भक्ता सन्ति भूतले एकवर्णा भविष्यन्ति मद्भक्तेषु गतेषु च मद्भक्तशून्या पृथिवी कलिग्रस्ता भविष्यति एतस्मिन्नन्तरे तत्र कृष्णदेहात् विनिर्गतः चतुर्भुजश्च पुरुषः शतचन्द्रसमप्रभः शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छनः सुन्दरं रथमारुह्य श्रीरोदं स जगामः सिन्धुकन्या च प्रययो स्वयं मूर्तिमती सती श्रीकृष्ण मनसा जाता मर्त्यलक्ष्मीर्मनोहरा श्वेतद्वीपं गते विष्णो जगत्पालनकर्तरी शुद्धसत्त्वस्वरूपे च द्विधारूपो बभूव सः दक्षिणांशश्च द्विभुजो गोपबारकरूपकः नवीन जलदश्यामः शोभितपीतवाससा श्रीवंशवदन श्रीमान् सस्मित पद्मलोचनः शतकोटिन्दु सौन्दर्यं शतकोटिस्मरप्रभां दधान परमानन्दः परिपूर्णतम प्रभुः परं धाम परं ब्रह्म स्वरूपो निर्गुण स्वयं परमात्मा च सर्वेषां भक्तानुग्रह विग्रह नित्यदेहश्च भगवान् ईश्वर प्रकृति परः योगिनोऽयं वदन्त्येवं ज्योतिरूपं सनातनम् ज्योतिरम्यन्तरे नित्यरूपं भक्ता विदन्ति यं वेदा वदन्ति सत्यं यं नित्यमाद्यं विचक्षणाः यं वदन्ति सुरा सर्वे परं स्वेच्छामयं प्रभुं सिद्धेन्द्रमुनयः सर्वे सर्वरूपं वदन्ति यम् यम निर्वचनीयं च योगीन्द्र शंकरो वदेत् स्वयं विधाता प्रवदेत् कारणानां च कारणं शेषो वदेदनन्तं यं नवधारूपमीश्वरं तर्काणामेव षण्णां च षड्विधं रूपमीप्सितम् वैष्णवानामेकरूपं वेदानामेकमेव च
पुराणानामेकरूपं तस्मान्नवविधं स्मृतम् न्यायो निर्वचनीयं च यं मतं शंकरो वदेत् नित्यं वैशेषिकाश्चाद्यं तं वदन्ति विचक्षणाः सांख्य वदन्ति तं देवं ज्योतिरूपं सनातनम् मीमांसा सर्वरूपं च वेदांत सर्वकारणम् पातंजलोप्यनन्तं च वेदा सत्यस्वरूपकम् स्वेच्छामयं पुराणं च भक्ताश्च नित्य विग्रहम् सोयं गोलोकनाथश्च राधेशो नन्दनन्दनः गोकुले गोपवेशश्च पुण्ये वृन्दावने वने चतुर्भुजश्च वैकुण्ठे महालक्ष्मीपति स्वयं नारायणश्च भगवान् यन्नाम मुक्तिकारणम् सकृन्नारायणेत्युक्त्वा पुमान् कल्पशतत्रयम् गङ्गादि सर्वतीर्थेषु स्नातो भवते नारद सुनन्दनन्दकुमुदै पार्षदै परिवारितः शङ्खचक्रगदापद्मधरश्रीवत्सलाञ्छनः कौस्तुभेन मनीन्द्रेण भूषितो वनमालया देवैस्तुतश्चयानेन वैकुण्ठं स्वपदं ययौ गते वैकुण्ठनाथे च आदेशश्च स्वयं प्रभुः चकारवंशी शब्दं च त्रैलोक्यमोहनं परम् मूर्च्छां प्रापुर्देवगणा मुनयश्चापि नारद अचेतना बभूवश्च मायया पार्वतीं विना उवाच पार्वतीदेवी भगवन्तं सनातनम् विष्णुमाया भगवती सर्वरूपा सनातनी परब्रह्म स्वरूपाया परमात्म स्वरूपिणी स्वगुणा निर्गुणा सा च परा स्वेच्छामयी सती पार्वत्युवाच एकाहं राधिका रूपा गोलोके रासमण्डले रासशून्यं च गोलोकं परिपूर्ण कुरु प्रभो गच्छ त्वं रथमारुह्य मुक्ता माणिक्यभूषितं परिपूर्णतमाहं च तव वंहस्थलस्थिता तवाज्ञया महालक्ष्मीरहं वैकुण्ठगामिनी सरस्वती च तत्रैव वामे पार्श्वे हरेरपि तवाहं मनसा जाता सिन्धुकन्या तवाज्ञया सावित्री वेदमाताहं कलया विधि सन्निधौ तैजसो सर्वदेवानां पुरा सत्ये तवाज्ञया अधिष्ठानं कृतत्तत्र धृतं देव्या शरीरकम् शुम्भादयश्च दैत्याश्च निहताश्चावलीलया दुर्गनिहत्य दुर्गाहं त्रिपुरा त्रिपुरे वधे निहत्य रक्तबीजं च रक्तबीजविनाशिनी तवाज्ञया दक्षकन्या सती सत्यस्वरूपिणी
योगेन त्यक्त्वा देहं च शैलजाहं तवाज्ञया त्वया दत्त्वा शंकराय गोलोके रासमण्डले विष्णुभक्तेरहं तेन विष्णुमाया च वैष्णवी नारायणस्य मायाहं तेन नारायणी स्मृता कृष्णप्राणाधिकाहं च प्राणाधिष्ठात्रो देवता महाविष्णोश्च वासोश्च जननीराधिका स्वयं तवाज्ञया पञ्चदाहं पञ्चप्रकृतिरूपिणी कलाकलांशयाहं च देवपत्नयो गृहे गृहे शीघ्रं गच्छ महाभाग तत्राहं विरहातुरा गोविभिः सहितारासं भ्रमन्ति परितः सदा पार्वती वचनं श्रुत्वा प्रहस्य रसिकेश्वरः रत्नयानं समारुह्य ययो गोलोकमुत्तमम् पार्वती बोधयामास स्वयं देवगणं तथा मायावंशेरवाच्छन्नं विष्णुमाया सनातनी कृत्वा ते हरे शब्दं च स्वगृहं विस्मयं ययुः शिवेन सार्धं दुर्गा सा प्रहृष्टा स्वपुरं ययो अतः कृष्णं समायान्तं राधा गोपी गणैः सह अनुव्रजं ययो हृष्टा सर्वज्ञा प्राणवल्लभम् दृष्ट्वा समीपमायान्तम् अवरुह्य रथात् सती प्रणनाम जगन्नाथं शिरसा सखीभिः सह गोपा गोप्यश्च मुदिताः प्रफुल्लवदनेक्षणाः द्वन्द्वबिम्बादयामासुरीश्वरागमनोत्सुकाः विरजां च समुत्तीर्य दृष्ट्वा राधां जगत्पतिः अवरुह्य रथात्तोरणं गृहीत्वा राधिकाकरं शतशृङ्गं च बभ्राम सुरम्यं रासमण्डलम् दृष्ट्वाक्षयवटं पुण्यं पुण्यं वृन्दावनं ययो तुलसीकाननं दृष्ट्वा प्रययो मालतीवनं वामे कृत्वा कुन्दवनं माधवीकाननं तथा स्वामे कृत्वा कुन्दवनं माधवीकाननं तथा चकार दक्षिणे कृष्णश्चम्पकारण्यमीप्सितम् चकार पश्चात्तूर्णं च चारुचन्दनकाननम् ददर्श पुरतो रम्यं राधिकाभवनं परम् उवास राधया सार्धं रत्नसिंहासने वरे सकर्पूरं च ताम्बूलं भुभुजे वासितं जलम् सुष्वाप पुष्पतल्पे च सुगन्धि चन्दनार्चिते सरे मे रामया सार्धं निमग्नो रससागरे इत्येवं कथितं सर्वं धर्मवक्त्राच्च यच्छ्रुतं गोलोकारोहणं रम्यं किं भूय श्रोतुमिच्छसि इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे उत्तरार्धे नारायण नारद संवादे गोलोकारोहणं नामैकोनत्रिंशदधिकशततमोऽध्यायः।